सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वताय च दूरे वताय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अंड ब्रह्मांड कोटि अखिल परिपालना पूरणा जगकारणा सत्य देव देव प्रिया वेद वेदांत सारा यज्ञ यज्ञोमया निश्चला दुष्ट निग्रह सप्तलोक संरक्षणा